हर हर महादेव। अथ श्री शिवसहस्रनामस्तोत्रम्। सूत उवाच। श्रूयतां भो ऋषिश्रेष्ठा येन तुष्टो महेश्वरः तदहं कथयाम्यद्य शैवन्नाम सहस्रकम्। श्रीविष्णुरुवाच। शिवो हरो मृडो रुद्रः पुष्करः पुष्पलोचनः अर्थिगम्यः सदाचारः शर्वशम्भुर्महेश्वरः चन्द्रापीडश्चन्द्रमौलिर्विश्वं विश्वम्भरेश्वरः वेदान्तसारसन्दोहः कपाली नीललोहितः ध्यानाधारो परिच्छेद्यो गौरीभर्ता गणेश्वरः अष्टमूर्ति विश्वमूर्तिस्त्रिवर्गस्वर्गसाधनः ज्ञानगम्यो दृढप्रज्ञो देवदेवस्त्रिलोचनः वामदेवो महादेवः पटुः परिदृढो दृढः विश्वरूपो विरूपाक्षो वागीशशुचिसत्तमः सर्वप्रमाणसंवादी वृषाङ्गो वृषवाहनः ईशः पिनाकिखट्वाङ्गी चित्रवेषश्चिरन्तनः तमोहरो महायोगी गोप्ता ब्रह्मा च धूर्जटिः कालकालः कृत्तिवासः सुभगः प्रणवात्मकः उन्नतः पुरुषो जुष्यो दुर्वासः पुरुषासनः दिव्यायुधस्कन्दगुरुः परमेष्टि परात्परः अनादिमध्यनिधनो गिरीशो गिरिजाधवः कुबेरबन्धु श्रीकण्ठो लोकवर्णोत्तमो मृदुः समाधिवेद्यः भूतण्डी नीलकण्ठः परश्वती विशालाक्षो मृगव्याधः सुरेशः सूर्यतापनः धर्मधाम क्षमाक्षेत्रं भगवान् भगनेत्रवेत् उग्रः पशुपतिस्ताक्षः प्रियभक्तः परन्तपः दाता दयाकरो दक्षः कपर्दी कामशासनः श्मशाननिलयः सूक्ष्मः श्मशानस्थो महेश्वरः लोककर्ता मृगपतिर्महाकर्ता महोषधिः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिसुनीतिशुद्धात्मा सोमः सोमरतः सुखी सोमपोमृतपः सौम्यो महातेजा महाद्युतिः तेजोमयो मृतमयो अन्नमयश्च सुधापतिः अजातशत्रुरालोकः सम्भाव्यो हव्यवाहनः लोककारो वेदकरः सूत्रकारः सनातनः महर्षिकपिलाचार्यो विश्वदीप्तस्त्रिलोचनः पिनाकपाणिर्भूदेवः स्वस्तितः स्वस्तिकृत्सुधिः धातृधामाधामकरः सर्वकः सर्वगोचरः ब्रह्मसृग्विश्वसृक्सर्गः कर्णिकारप्रियः कविः शाखो विशाखोशाखः शिवो भिषगनोत्तमः गङ्गाप्लवोदको भव्यः पुष्कलस्तपितस्थिरः विजितात्मा विधेयात्मा भूतवाहनसारथिः सगणो गणकायश्च सुकीर्तिश्चिन्नसंशयः कामदेवः कामपालो भस्मोद्धूलितविग्रहः भस्मप्रियो भस्मशायी कामीकान्तः कृतागमः समावर्तो निवृत्तात्मा धर्मपुञ्जः सदाशिवः अकल्मषश्चतुर्बाहुर्दुरावासो दुरासदः दुर्लभो दुर्गमो दुर्गः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुतन्तुस्तन्तुवर्धनः शुभाङ्गो लोकसारङ्गो जगदीशो जनार्दनः भस्मशुद्धिकरो मेरु रोजस्वी शुद्धविग्रहः असाध्यः साधुसाध्यश्च भृत्यमर्कटरूपदृक् हिरण्यरेतः पौराणो रिपुजीवहरो बली महारथो महागर्तः सिद्धो वृन्दारवन्दितः व्याघ्रचर्माम्बरो व्याली महाभूतो महानिधिः अमृताशो मृतवपुः पञ्चजन्यः प्रभञ्जनः पञ्चविंशतितत्त्वस्थः पारिजातः परात्परः सुलभः सुव्रतः शूरो ब्रह्मवेदनिधिर्निधिः वर्णाश्रम गुरुर्वर्णी शत्रुजिच्छत्रुतापनः आश्रमः क्षमणक्षामो ज्ञानवान् चलेश्वरः प्रमाणभूतो दुर्गेयः
सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गुणराशिर्गुणाकरः सत्यः सत्यपरो दीनो धर्माङ्गो धर्मशासनः अनन्तदृष्टिरानन्दो दण्डो दमयिता दमः अभिवाद्यो महामायो विश्वकर्म विशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषप्रच्छन्नो जितकामोजितप्रियः कल्याणप्रकृतिः कल्पः सर्वलोकप्रजापतिः तरस्वी तारको धीमान् प्रधानः प्रभुरव्ययः लोकपालोऽन्तर्हितात्मा कल्पादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञो अनियमो नियताश्रयः चन्द्रसूर्यशनिः केतुर्वराङ्गो विद्रुमच्छविः भक्तिवश्यः परब्रह्म मृगबाणार्पणो नगः अद्रिर्दयालः कान्तः परमात्मा जगद्गुरुः सर्वकर्मालयस्तुष्टो मङ्गल्यो मङ्गलावृतः महातपा दीर्घतपास्थविष्टस्थविरो ध्रुवः अहः संवत्सरो व्याप्तिः प्रमाणं परमन्तपः संवत्सरकरो मन्त्र प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरस्सिद्धो महारेता महाबलः योगी योग्यो महातेजास् सिद्धि सर्वादिरग्रहः वसुर्वसुमनः सत्यः सर्वपापहरो हरः सुकीर्ति शोभनः श्रीमान् वेदाङ्गो वेदविन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनाथो दुराधरः अमृतः शाश्वतः शान्तो बाणहस्तः प्रतापवान् कमण्डलुधरो धन्वी अवाङ्कमनसगोचरः अतीन्द्रियो महामायस् सर्ववासश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो भूतचारी पुरन्दरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् सर्वाचार्यो मनोगतिः बहुश्रुतो महामायो नियतात्मा ध्रुवो ध्रुवः ओजस्तेजोद्युतिधरो जनकः सर्वशासनः नृत्यप्रियो नित्यनृत्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरो बुधो मन्त्रः समानसारसंप्लवः युगादिकृत्युकावर्तो गम्भीरो वृषवाहनः इष्टो विशिष्टशिष्टेष्टः सुलभः सारशोधनः तीर्थरूपस्तीर्थनामा तीर्थदृश्यस्तु तीर्थतः अपान्निधिरधिष्ठानन् दुर्जयो जयकालवेत् प्रतिष्ठितः प्रमाणज्ञो हिरण्यकवचो हरिः विमोचनसुरगणो विद्येशो बिन्दुसंश्रयः बालरूपो बलोन्मत्तो अविकर्ता गहनो गुहः करणं कारणं कर्ता सर्वबन्धविमोचनः व्यवसायो व्यवस्थानस्थानदो जगदातिजः गुरुदो ललितो भेदो भावात्मात्मनि संस्थितः वीरेश्वरो वीरभद्रो वीरासनविधिर्विराट् वीरचूडामणिर्वेत्ता चिदानन्दो नदीधरः आज्ञाधारस्त्रिशूली च शिपिविष्टशिवालयः वालखिल्यो महाचापस्त्रिग्मांशुर्बधिरः खगः अभिरामः सुब्रह्मण्यं सुतापतिः मघवान् कौशिको गोमान् विरामः सर्वसाधनः ललाटाक्षो विश्वदेहः सारसंसारचक्रवृत् अमोघदण्डो मध्यस्थो हिरण्यो ब्रह्मवर्चसी परमार्थः परो मायी शम्बरो व्याघ्रलोचनः रुचिर्विरञ्चिः सर्वबन्धुर्वाचस्पतिरहर्पतिः रविर्विरोचनस्कन्दः शास्ता वैवस्वतो यमः युक्तिरुन्नतकीर्तिश्च सानुरागः पुरञ्जयः कैलासाधिपतिः कान्तः सवितारविलोचनः विद्वत्तमो वीतभयो विश्वभर्ता निवारितः नित्यो नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवा विश्वसहो ध्येयो दुःस्वप्ननाशनः उत्तारणो दुष्कृतिः विज्ञेयो दुस्सहो भवः अनादिर्भुवो लक्ष्मी
किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरो रुचिराङ्गदः जननो जनजन्मादिः प्रीतिमानीति माधवः वसिष्ठः कश्यपो भानुर्भीमो भीमपराक्रमः प्रणवः सत्पथाचारो महाकोशो महाधनः जन्माधिपो महादेवः सकलागमपारगः तत्त्वं तत्त्वविदीकात्मा विभुर्विश्वविभूषणः ऋषिर्ब्रह्मण ऐश्वर्य जन्म मृत्युजरातिकः पञ्चयज्ञसमुत्पत्तिर्विश्वेशो विमलोदयः आत्मयोनिरनादन्तो वत्सलो भक्तलोकदृक् गायत्रीवल्लभः प्रांशुर् विश्वावासः प्रभाकरः शिशुर्गिरिरतः सम्राट् शुषेणः सुरशत्रुः अमोघरिष्टनेमिश्च मुकुन्दो विगतज्वरः स्वयं ज्योतिस्तनुज्योतिरात्मज्योतिरचञ्चलः पिङ्गलः कपिलश्मश्रुर्बालनेत्रस्त्रयीतनु ज्ञानस्कन्दो महानीतिर्विश्वोत्पत्तिरुपप्लवः भगो विवस्वानादित्यो योगपारो बृहस्पतिः कल्याणगुणनामा च पापः पुण्यदर्शनः उदारकीर्तिरुद्योगी सद्योगी सदसन्मयः नक्षत्रमालिनाकेशः स्वाधिष्ठानपदाश्रयः पवित्रः पापहारी च मणिपूरो नभो गतिः हृत्पुण्डरीकमासीनः शक्रशान्तो वृषाकपिः उष्णो गृहपतिः कृष्णः समर्थो नर्थनाशनः अधर्मशत्रुरज्ञेयः पुरुहूतः पुरश्रुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगद्धितैषी सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान् नानाभूतरतो ध्वनिः अरागो नयनाध्यक्षो विश्वामित्रो धनेश्वरः ब्रह्मज्योतिर्वसुधामा महाज्योतिरनुत्तमः मातामहो मातरेष्वा नभस्वानागहारदृक् पुलस्त्यः पुलहोकस्त्यो जातुकर्ण्यः पराशरः निरावरणनिर्वारो वैरञ्चो विष्टरश्रवः आत्मभूरनिरुद्धोतिर्ज्ञानमूर्तिर्महायशः लोके वीराग्रणिर्वीरश्चण्डः सत्यपराक्रमः व्यालकल्पो महाकल्पः कल्पवृक्षः कलाधरः अलङ्करिष्णुर्रचलो रोचिष्णुर्विक्रमोन्नतः आयुष्शब्दपतिर्वाग्मी प्लवनशिखिसारथिः असंसृष्टोतिथिशक्र प्रमाथीपादपासनः वसुश्रवा कव्यवाह प्रतप्तो विश्वभोजनः जप्यो जरादिशमनो लोहितश्च तनूनपात् बृहद्दश्वो नभो योनि सुप्रतीस्तस्तमिस्रः निदाघस्तपनो मेघः स्वक्षः परपुरञ्जयः सुखानिलः सुनिष्पन्नः सुरभे शिशिरात्मकः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः अङ्गीरा गुरुरात्रेयो विमलो विश्ववाहनः पावनः सुमतिर्विद्वांस्त्रैविद्यो वरवाहनः मनोबुद्धिरहङ्कारः क्षेत्रज्ञः क्षेत्रपालकः जमदग्निर्बलनिधिर्विगालो विश्वगालवः अघोरोन्नुत्तरो यज्ञः श्रेष्ठो निःश्रेयसप्रदः शैलो गगनकुन्दाभो दानवारीररिन्दमः रजनीजनकश्चारुर्निःशैलो लोकशैलदृक् चतुर्वेदश्चतुर्भावश्चतुरश्चतुरप्रियः आम्नायोतसमाम्नायस्तीर्थदेवः शिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्णायको न्यायी न्यायगम्यो निरञ्जनः सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डो विरूपविक्रान्तो दण्डी दान्तो गुणोत्तमः पिङ्गलाक्षो जनाध्यक्षो नीलग्रीवो निरामयः सहस्रबाहो सर्वेशः शरण्यः सर्वलोकदृक् पद्मासनः परञ्ज्योतिः
पारम्पर्यफलप्रदः पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणः परावरज्ञो वरदो वरेण्यश्च महास्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामित्रो देवासुरमहेश्वरः देवासुरेश्वरो दिव्यो देवासुरमहाश्रयः देवदेवो नयोचिन्त्यो देवतात्मात्मसम्भवः सद्यो निरसुरव्याजो देवसिंहो दिवाकरः विबुधाग्रचरश्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखिश्रीपर्वतप्रियः वज्रहतस्थितखड्गो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नन्दी नन्दीश्वरो नन्दो नग्नव्रतधरः शुचिः लिङ्गाध्यक्षसुराध्यक्षो युगाध्यक्षो युगापहः सधर्मा स्वगतः स्वर्ग स्वरमयस्वनः बाणाध्यक्षो बीजकर्ता धर्मकुद्धर्मसम्भवः दम्भो लोभोऽर्थविच्छम्भुः सर्वभूतमहेश्वरः श्मशाननिलयस्रक्षः सेतुरप्रतिमाकृतिः लोकोत्तरस्फुटालोकस्त्र्यम्बको नागभूषणः अन्धकारिर्मखद्वेषी विष्णुकन्धरपातनः हीनदोषो क्षयगुणो दक्षारिपुषदन्तभेद धूर्जटिखण्डपरशुः सकलो निष्कलो नगः अकालः सकलाधारः पाण्डुराभो मृडो नटः पूर्णः पुरयिता पुण्यः सुकुमारः सुलोचनः सामगेयप्रियो क्रूरः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो जटिलो जीवितेश्वरः जीवितान्तकरो नित्यो वसुरेता वसुप्रदः सद्गतिसिद्धितसिद्धिः सज्जातिः खलकण्टकः कलाधरो महाकाल भूतः सत्यपरायणः लोकलावण्यकर्ता च लोकोत्तरसुखालयः चन्द्रसञ्जीवनशास्ता लोकगूढो महाधिपः लोकबन्धुरलोकनाथ कृतज्ञः कृतिभूषणः अनपायोऽक्षरः कान्तः सर्वशस्त्रभृताम्बरः तेजोमयो द्युतिधरो लोकनामग्रणीरणुः शुचिस्मितः प्रसन्नात्मा दुर्जेयो दुरतिक्रमः ज्योतिर्मयो जगन्नाथो निराकारो जलेश्वरः तुम्बवीणो महाकायो विशोकशोकनाशनः त्रिलोकपस्त्रिलोकेशः सर्वशुद्धिरधोक्षजः अव्यक्तलक्षणो देवो व्यक्तो व्यक्तो विशाम्पतिः वीरशीलो वरगुणस्सारो मानधनो यमः ब्रह्मा विष्णुप्रजापालो हंसो हंसगतिर्वयः वेदा विधाता धाता च स्रष्टा हर्ता चतुर्मुखः कैलासशिखरावासी सर्वावासी सदा गतिः हिरण्यगर्भो द्रुहिणो भूतपालोऽथ भूपतिः सद्योगी योगविद्योगी वरदो ब्राह्मणप्रियः देवप्रियो देवनाथो देवको देवचिन्तकः विषमाक्षो विशालाक्षो वृषदो वृषवर्धनः निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवः दर्पः दर्पदो दृप्तः सर्वर्तु परिवर्तकः सहस्रजी सहस्रार्ची स्निग्ध प्रकृतिदक्षिणः भूतभव्य भवन्नाथो प्रभवो भूतिनाशनः अर्थोऽनर्थो महाकोशः परकार्यैकपण्डितः निष्कण्टकः कृतानन्दो निर्व्याजो व्याजमर्दनः सत्त्ववान् सात्विकः सत्यः कीर्तिस्नेहकृतागमः अकम्पितो गुणग्राही नैकात्मा नैककर्मकृत् सुप्रीतसुखदः सूक्ष्मः सुकरो दक्षिणानिलः नन्दिस्कन्दोधरो धूर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसत्त्वो गोविन्दः सत्त्ववाहनः धृतः स्वधृतः सिद्धः पूतमूर्तिर्यशोधनः
वाराह शृङ्गतृक्शृङ्गी बलवानेकनायकः श्रुतिप्रकाश श्रुतिमान् एकबन्धुरनेकदृक् श्रीवत्सल शिवारम्भ शान्तव्रतस्तमो यशः भूयशो भूषणो भूति भूतिकृद्भूतभावनः अकम्पो भक्तिकायस्तु कालहानीललोहितः सत्यव्रतमहात्यागी नित्यशान्तिपरायणः परार्थवृत्तिवरदो विरक्तस्तु विशारदः शुभदः शुभकर्ता च शुभनामा शुभस्वयम् अर्थितो गुणसाक्षी यकर्ता कनकप्रभः स्वभावभद्रो मध्यस्थः शत्रुघ्नो विघ्ननाशनः शिखण्डी कवची शूली जटीमुण्डी च कुण्डली अमृतः सर्वदृक्सिंहस्तेजो राशिर्महामणिः असंख्येयो प्रमेयात्मा वीर्यवान् वीर्यकोविदः वेद्यश्चैव वियोगात्मा परावरमुनीश्वरः अनुत्तमो दुराधर्षो मधुरः प्रियदर्शनः सुरेशः शरणः सर्वः शब्दब्रह्मससाङ्गतिः कालपक्षः कालकालः कङ्किणी कृतवासुकिः महेश्वासो महीभर्ता निष्कलङ्को वृषुङ्खलः द्युमणिस्तरणिर्धन्यः सिद्धितः सिद्धिसाधनः विश्वतः संवृतस्तुत्यो व्यूढोरस्को महाभुजः सर्वयोनिर्निरातङ्को नरनारायणप्रियः निर्लेपो निष्प्रपञ्चात्मा निर्व्यङ्गो व्यङ्गनाशनः स्तवस्तवप्रियस्तोता व्यासमूर्तिर्निरङ्कुशः निरवद्यमयोपायो विद्याराशिरसप्रियः प्रशान्तबुद्धिरक्षुण्ण संग्रही नित्यसुन्दरः वैराग्यधुर्यधात्रीश सङ्कल्पशर्वरीपतिः परमार्थगुरुदत्तः सुरिराश्रितवत्सलः सोमो रसज्ञो रसतः सर्वसत्त्वावलम्बनः एवं नाम्नां सहस्रेण तुष्टावहि हरं हरिः प्रार्थयामास शम्भुं वै पूजायामास पङ्कजः ततः स कौतुकी शम्भुश्चकार चरितं द्विजः महद्भूतं सुखकरं तदेव शृणुतादरात् इति श्रीशिवमहापुराणे चतुर्थ्यां कोटिरुद्रसंहितायां शिवसहस्रनामवर्णनं नाम पञ्चत्रिंशोऽध्यायः। हर हर महादेव हर हर महादेव।